सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। ईश्वरदर्शनं। कश्चन महात्मा कदाचित् कश्चन युवकः तम् उपसर्प्य अपृच्छत्, महाभाग, ईश्वरं प्रत्यक्षं द्रष्टुं शक्यते किम् इति। कुतो न? अवश्यं शक्यते। तदस्तु, अहं भवन्तम् एकं प्रश्नं पृच्छामि। स्वशरीरं भवान् द्रष्टुं शक्नोति किम् इति अपृच्छत् महात्मा। श्रीमन्, मम शरीरं सुष्ठु द्रष्टुम् अहं समर्थः अस्मि एव, अवदत् युवकः। एवं तर्हि सकृत् स्वशरीरं समग्रं दृश्यताम्। स्वशरीरं दृष्ट्वा सः युवकः अवदत्, मया स्वशरीरं दृष्टम् एव। सर्वाणि अङ्गानि दृष्टानि किम्? आम्, सकलं दृष्टं। किं भवता स्वस्य पृष्ठभागः दृष्टः? महोदय, पृष्ठभागः द्रष्टुं न शक्यः। अस्तु नाम, पुरोभागस्य सर्वाणि अङ्गानि द्रष्टुं शक्यानि किम्? आम् इति अवदत् युवकः। पुरोभागस्य प्रधानम् अङ्गं मुखं। किं भवान् स्वमुखं द्रष्टुं शक्नोति? महोदय, मम मुखं मया द्रष्टुं न शक्यं। तदा महात्मा अवदत्, वत्स, शरीरस्य सर्वाणि अङ्गानि द्रष्टव्यानि चेत् पुरतः पृष्ठतः च दर्पणः स्थापनीयः। एवमेव ज्ञानस्वरूपस्य ईश्वरस्य दर्शनार्थम् ईश्वरकृपा गुरुकृपा च आवश्यकी। गुरुकृपया एव ईश्वरकृपाप्राप्तिः सम्भवति इति। एतत् श्रुत्वा सः युवकः स्वदोषं ज्ञात्वा महात्मानं साष्टाङ्गं नमस्कृतवान्।